जरा ठहरिए। सुबह से आपने अपनी उंगलियों को ना जाने कितनी बार स्क्रीन पर स्क्रॉल की होंगी। न जाने कितने मंत्र, कितने टोटके और कितने दावे आपके कानों में गूंजे होंगे। लेकिन एक सच पूछें, क्या आपकी तिजोरी का ताला खुला? क्या आपके दिमाग की उलझन कम हुई? राधे राधे, जय श्री कृष्ण। स्वागत है आप सभी का एक बार फिर से आपके अपने चैनल कर्म वेदिका पर। देखिए, YouTube पर मंत्रों का मेला लगा है, पर कर्म वेदिका पर आज मेला नहीं, सर्जिकल स्ट्राइक होने जा रही है। आपकी बुद्धि पर और आपकी व्यापारिक मंदाग्नि पर। दुनिया कहती है कि मेहनत करो, हम कहते हैं कि पहले उस बुद्धि को जागृत करो जो मेहनत को धन में बदलना जानती हो। आज बुधवार है। अगर आज भी आपका व्यापार ठप है तो समझ लीजिए कि आपके ग्रहों का राजकुमार बुध सोया हुआ है। आज मैं आपके लिए कोई नया चमत्कार नहीं, बल्कि बुध देव के वो 25 गुप्त नाम लेकर आई हूँ जिन्हें सुनने के बाद आपकी बुद्धि और आपके व्यापार का अंदाज बदल जाएगा। सीधे बैठिए, क्योंकि आज आप सिर्फ एक मंत्र नहीं बल्कि अपनी सफलता का ब्लूप्रिंट सुनने जा रहे हैं। अथ विनियोगः। अस्य श्री बुध पंचविंशति नाम स्तोत्रस्य नारद ऋषिः अनुष्टुप छन्दः। बुधो देवता बुद्धि विवृद्धे व्यापार लाभाय और स्थिर लक्ष्मी प्राप्तये जपे विनियोगः। बुधो बुद्धिमतं श्रेष्ठो बुद्धि सौम्या शुभप्रदः। वाचास्पतिः सुप्रसन्नो विद्वांसशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धि सौम्यः शुभप्रदः। वाचास्पतिः सुप्रसन्नो विद्वांसशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धि सौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांसशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धि सौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांसशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो
सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो
विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी
श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो
बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः
सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः। वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि। सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः। सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो
बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः
सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो
बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः
महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्
बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांस सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांस सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांस सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांस सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांस सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांस सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांस सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि
सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्
बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि
सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांश्च सृजयात्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्
बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्या शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वांक्षशिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि
सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्। बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्। रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी। श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान्।
बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचास्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान् रौहणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधः सर्वाधिपो महान् बुधो बुद्धिमतं श्रेष्ठो बुद्धिसौम्यः शुभप्रदः वाचस्पतिः सुप्रसन्नो विद्वान् च शिज आत्मवान्
रोहिणीयश्च तारापुत्रः शीलवान् गुणवान् निधि सोमपुत्रो महाप्राज्ञः सौम्यः सोमप्रियः सुखी श्रीमान् सुखप्रदः शूरो सर्वविद सत्यवाक् शुचिः सर्वशास्त्रपारगश्च बुधा सर्वाधिपो महान्। अर्थात जो स्वयं परम ज्ञानी हैं, बुद्धिमानों में सबसे श्रेष्ठ, जिनकी बुद्धि शांत और स्थिर है, शुभ फल देने वाले हैं, वाणी के स्वामी हैं, जो हमेशा प्रसन्न रहते हैं, समस्त विद्याओं के ज्ञाता हैं, चंद्रमा के पुत्र हैं, जो अपनी आत्मा और शक्तियों को पहचानते हैं, रोहिणी नक्षत्र से संबंध रखने वाले, देवी तारा के पुत्र, उत्तम चरित्र वाले, अनंत गुणों के स्वामी, समस्त निधियों का भंडार, चंद्रमा के पुत्र, अत्यंत तीक्ष्ण बुद्धि वाले, सौम्य स्वभाव वाले, जिसे चंद्रमा अत्यंत प्रिय है, समस्त सुखों से संपन्न, ऐश्वर्य और वैभव से युक्त, दूसरों को सुख देने वाले, पराक्रमी और साहसी, सब कुछ जानने वाले, जिसकी वाणी सत्य हो, पवित्र और शुद्ध, समस्त शास्त्रों में निपुण, जो सबका अधिपति और स्वामी है, जो अनंत और विशाल है, ऐसे परम ज्ञानमयी श्री महात्मन बुद्ध को हम प्रणाम करते हैं। जब आप वाचस्पति नाम का जप सुनते हैं तो आपकी वाणी में वो आकर्षण आता है जो एक हारी हुई डील को भी जीत में बदल देता है। जब आप निधि नाम सुनते हैं तो आपके व्यापार की रुकी हुई बरकत फिर से लौटने लगती है। इन नामों की 108 माला आपके व्यापारिक स्थल की दीवारों को नहीं, आपके भाग्य की दीवारों को हिला देगी। कर्म वेदिका पर हम केवल शब्द नहीं बांटते, हम समाधान की वो चाबी देते हैं जो हजारों सालों से हमारे ऋषियों ने संभाल कर रखी थी। पर याद रखिए, मंत्र तभी काम करता है जब आपका पात्र साफ हो। अगर व्यापार में सब कुछ सही होने के बाद भी बरकत नहीं हो रही तो अपनी कुंडली के उस कोने को झांकना जरूरी है जहां बुध या राहु आपके लाभ को सोख रहे हैं। अपनी पत्रिका के उस छिपे हुए सच को जानने के लिए जो आपकी तिजोरी की चाबी बन सकता है, आप स्क्रीन पर दिए गए नंबर पर कर्म वेदिका से जुड़ सकते हैं। सही दिशा ही सही दशा तय करती है। मिलते हैं अगले वीडियो में, तब तक के लिए अपना और अपनों का ख्याल रखिए। राधे राधे, जय श्री कृष्ण।